नमो नमः, सर्वेभ्य नमः। ऑनलाइन संस्कृत कक्षायां एकवारं पुनः भवतां सर्वेषां स्वागतम्। अहम् अग्निमित्रः। अद्य वयम् अष्टमी कक्षायाः तृतीयं पाठं पठिष्यामः। बालकाः, अत्र तृतीये पाठे ख भाग अपि वर्तते। अस्मिन् ख भागे वर्णानाम् उच्चारण स्थानानि सन्ति। अत्र स्थानदृष्ट्या वर्णानाम् सारणी प्रदत्ता वर्तते। तत्र ध्यानं दातव्यम्। सर्वप्रथमं उच्चारण स्थानानि, तत्पश्चात स्वराः, वर्गीय व्यंजनानि, अवर्गीय व्यंजनानि, वर्णस्य उच्चारण स्थान जन्य नामानि, तत्र सारणी मध्ये उल्लेखितानि वर्तते। तत्र सर्वप्रथमं कंठः, उच्चारण स्थानम् अस्माकम् अस्ति कंठः। अ आ क ख ग घ ङ ह, एते वर्णा कंठवर्णाः सन्ति। अर्थात् एषाम् उच्चारणं कंठ इति स्थानात् भवति। द्वितीय उच्चारण स्थानम् अस्ति तालुः। ई ई च छ ज झ ञ ष य, एतेषां वर्णानाम् उच्चारणं तालु इति स्थानात् भवति। अस्मात् एते तालव्यवर्णाः कथ्यन्ते। अग्रे तृतीयम् उच्चारणस्थानमस्ति मूर्धा। रि रि ट ठ ड ढ ण र ष, एतेषाम् अक्षराणाम् उच्चारणं मूर्धया भवति। अस्मात् एते वर्णा मूर्धन्यवर्णाः भवन्ति कथ्यन्ते च। चतुर्थः उच्चारणस्थानमस्ति दन्ताः। लृ त थ द ध न ल स, एतेषाम् अक्षराणाम् उच्चारणस्थानं दन्ताः भवन्ति। अस्मात् कारणात् एते वर्णाः दन्त्यवर्णाः कथ्यन्ते। अग्रिमः उच्चारणस्थानमस्ति ओष्ठौ। उ उ प फ ब भ म, एतेषां वर्णानाम् उच्चारणस्थानम् ओष्ठौ भवतः। अस्मात् एते वर्णा ओष्ठ्यवर्णा कथ्यन्ते। कण्ठतालुः। ए ऐ इति एतयोः वर्णयोः उच्चारणस्थानं कण्ठतालु अस्ति। अस्मात् एते वर्णा कण्ठतालव्यवर्णाः भवन्ति। अग्रे उच्चारणस्थानमस्ति कण्ठोष्ठम्। ओ औ इति एतयोः वर्णयोः उच्चारणस्थानं कण्ठोष्ठम् अस्ति। अस्मात् एतौ वर्णौ कण्ठोष्ठ्यवर्णाः भवन्ति। अग्रे उच्चारणस्थानमस्ति दन्तोष्ठम्। व
इति अस्य वर्णस्य उच्चारणं दन्तोष्ठम् अस्ति, अस्मात् एषः वर्णः दन्तोष्ठवर्णः कथ्यते। ततो अग्रे उच्चारणस्थानमस्ति नासिका, ङ ञ ण न म इति एतेषां पञ्चवर्णानाम् उच्चारणस्थानं नासिका अस्ति, अस्मात् एते वर्णा नासिक्यवर्णाः भवन्ति। यदि वयं सूत्रदृष्ट्या उच्चारणस्थान ज्ञातुम् इच्छामः तर्हि अस्माकं षष्ठीकक्षायाः चतुर्थे पाठे सूत्राणाम् उल्लेखः वर्तते, तस्य अपि वयं तत्र ऑनलाइन वीडियो द्रष्टुं शक्नुमः। प्रिय बालकाः, अस्मिन् पाठे अस्माभिः माहेश्वर सूत्राणां विषये, संस्कृत वर्णमाला विषये, वर्णानां उच्चारण विषये अध्ययनं कृतम्। अत्र गृहकार्यरूपेण अस्माभिः सर्वप्रथमं माहेश्वर सूत्राणि स्मरितानि, स्वर व्यंजन दृष्ट्या विभागपूर्वकं वर्णानां ज्ञानं स्मरणीयं, तथा च उच्चारण दृष्ट्या कस्य वर्णस्य किम् उच्चारणस्थानम् इति अपि विस्तृतरूपेण स्मरणं कर्तव्यम्। पुनः मिलामः, धन्यवादः।